अध शुक्लयजुर्वेदीय काण्वशाः बृहदारण्यक उपनिषत् प्रथमकाण्डं मधुकाण्डं द्वितीयोऽध्यायं ब्रह्मविद्याप्रकरणं चतुर्थब्राह्मणं मैत्रेयी ब्राह्मणम्। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्यासंवृताय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। ॐ पूर्णमदः पूर्णमिदं पूर्णाद् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। मैत्रेयी इति होवाच याज्ञवल्क्यः उद्यासन् वा अरेऽहम् अस्माद् स्नात अस्मि हन्दते अनया कात्यायनी अन्दं करवाणि इति। सा होवाच मैत्रेयी यन्नुमेयं भगो सर्वा पृथिवी वित्तेन पूर्णा स्याद् कथं तेन अमृता स्यामिति। नेति होवाच याज्ञवल्क्यः यथा एव उपकरणवतां जीवितं तथा एव ते जीवितं स्याद् अमृतत्वस्य तु न आशा अस्ति वित्तेन इति। सा होवाच मैत्रेयी येन अहं न अमृतस्यां किमहं तेन कुर्यां यद् एव भगवन् वेद तदेव मे ब्रूहि इति। स होवाच याज्ञवल्क्यः प्रिया वद अरे नः सदि प्रियं भाषसे एहि आस्व व्याख्यास्याम् इति ते व्याचक्षाणस्य तु मे निदिध्यासस्व इति। स होवाच न वारे पत्युः कामाय पदि प्रियो भवति आत्मनस्तु कामाय पदि प्रियो भवति। न वारे जायायै कामाय जाया प्रिया भवति आत्मनस्तु कामाय जाया प्रिया भवति। न वारे पुत्राणां कामाय पुत्राः प्रिया भवन्ति आत्मनस्तु कामाय पुत्राः प्रिया भवन्ति। न वारे वित्तस्य कामाय वित्तं प्रियं भवति आत्मनस्तु कामाय वित्तं प्रियं भवति। न वारे ब्रह्मणः कामाय ब्रह्म प्रियं भवति आत्मनस्तु कामाय ब्रह्म प्रियं भवति। न वारे क्षत्रस्य कामाय क्षत्रं प्रियं भवति आत्मनस्तु कामाय क्षत्रं प्रियं भवति। न वारे लोकानां कामाय लोकाः प्रिया भवन्ति आत्मनस्तु कामाय लोकाः प्रिया भवन्ति। न वारे देवानां कामाय देवाः प्रिया भवन्ति आत्मनस्तु कामाय देवाः प्रिया भवन्ति। न वारे भूतानां कामाय भूतानि प्रियाणि भवन्ति आत्मनस्तु कामाय भूतानि प्रियाणि भवन्ति। न वारे सर्वस्य कामाय सर्वं प्रियं भवति आत्मनस्तु कामाय सर्वं प्रियं भवति। आत्मा वा अरे द्रष्टव्यः श्रोतव्यः मन्तव्यः निदिध्यासितव्यः। मैत्रेयी आत्मनो वा अरे दर्शनेन श्रवणेन मत्या विज्ञानेन इदं सर्वं विदितम्। ब्रह्मतं परादाद् यो अन्यत्र आत्मनः ब्रह्म वेद क्षत्रं तं परादाद् यो अन्यत्र आत्मनः क्षत्रं वेद लोकाः तं पराधुर्युः यो अन्यत्र आत्मनः लोकान् वेद देवाः तं पराधुर्युः यो अन्यत्र आत्मनः
देवान् वेद भूतानि तं परा दुर्युः यो अन्यत्र आत्मनः भूतानि वेद सर्वं तं परादाद् यो अन्यत्र आत्मनः सर्वं वेद इदं ब्रह्म इदं क्षत्रम् इमे लोकाः इमे देवाः इमानि भूतानि इदं सर्वं यदयमात्मा स यदा दुन्दुभ्येः हन्यमानस्य न बाह्यान् शब्दान् शक्नुयाद् गृहणाय दुन्दुभ्येः तु ग्रहणेन दुन्दुभ्यां घातस्य वा शब्दः गृहीतः स यदा शङ्गस्य ध्यमायमानस्य न बाह्यान् शब्दान् शक्नुयाद् ग्रहणाय शङ्गस्य तु ग्रहणेन शङ्गध्वंस्य वा शब्दो गृहीतः स यदा वीणायै वाद्यमानायै न बाह्यान् शब्दान् शक्नुयाद् ग्रहणाय वीणायै तु ग्रहणेन वीणावादस्य वा शब्दो गृहीतः स यदा आर्द्रेदग्ने अभ्याहिताद् पृथग्धूमाः विनिच्छरन्ति एवं वा अरे अस्य महदो भूतस्य निःश्वसितम् एतत् ऋग्वेदः यजुर्वेदः सामवेदः अथर्वाङ्गिरसः इतिहासः पुराणम् विद्या उपनिषदः श्लोकाः सूत्राणि अनुव्याख्यानानि व्याख्यानानि अस्य एव एतानि निःश्वसितानि स यदा सर्वासाम् अपां समुद्रम् एकायनम् एवं सर्वेषां स्पर्शानां त्वकेकायनम् एवं सर्वेषां गन्धानां नासिके एकायनम् एवं सर्वेषां रसानां जिह्वे एकायनम् एवं सर्वेषां रूपाणां चक्षुः एकायनम् एवं सर्वेषां शब्दानां श्रोत्रम् एकायनम् एवं सर्वेषां सङ्कल्पानां मन एकायनम् एवं सर्वासां विद्यानां हृदयमेकायनम् एवं सर्वेषां कर्मणां हस्तौ एकायनम् एवं सर्वेषाम् आनन्दानाम् उपस्थ एकायनम् एवं सर्वेषां विसर्गाणां पायुः एकायनम् एवं सर्वेषां मध्वनां पादौ एकायनम् एवं सर्वेषां वेदानां वाक् एकायनम् स यथा सैन्धवगिल्यः उतके प्रास्ताम् उतकमेव अनुविलीयेत नः अस्य उद्ग्रहणाय इव स्याद् यतो यततु आददीत लवणमेव एवं वा अरे इदं महद्भूतम् अनन्दम् अपारं विज्ञानघन एव एतेभ्यो भूतेभ्यः समुद्धाय तानेव अनुविनश्यति न प्रेत्या संज्ञा अस्ति इति अरे ब्रवीमि इति होवाच याज्ञवल्क्यः सा होवाच मैत्रेयी अत्र एव मा भगवान् अमोमुहत न प्रेत्या संज्ञा अस्ति इति सहोवाच न वा अरे अहं मोहं ब्रवीमि अलं वा अरे इदं विज्ञानाय यत्र हि द्वैतमिव भवति तत् इतर इतरं जिघ्रति तत् इतर इतरं पश्यति तत् इतर इतरं शृणोति तत् इतर इतरम् अभिवदति तत् इतर इतरं मनुते तत् इतर इतरं विजानाति यत्र वा अस्य सर्वमात्मा एव अभूत् तत् केनकं जिघ्रेत् तत् केनकं पश्येत् तत् केनकं शृणुयात् तत् केनकम् अभिवदेत् तत् केनकं मन्वीत
तत्केनकं विजानीयाद् येन इदं सर्वं विजानाति तत्केन विजानाति विज्ञातारम् अरे केन विजानीयाद् इति। द्वितीयोऽध्यायः चतुर्थब्राह्मणं मैत्रेयीब्राह्मणं समाप्तम्। ओम नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः।